ओम श्रीमन्महीधरकुलोद्भव श्री वासुदेवाचार्य विरचित श्री गुरुराज स्तोत्रम श्रीमद्हनुमद्भीम मध्व वादिराजगुरुवंतर्गत श्री रामकृष्ण वेदव्यास हयवदनाय नमः। लक्ष्मीपतिं संप्रणम्य सर्वज्ञादिगुरूनपि कुर्वेऽहं वाजिवदनपदभृङ्गगुरुस्तुतिम्। कविकुलजलराशाबिन्दुरापूर्णबिम्बः कुशलललितवाणी सुन्दरास्याब्जबिम्बः हृदयनिलयमध्ये प्राणिनां प्राणनाथो जयति यतिवरोऽसौ वादिराजो हि नाथः। अजपदमुपरिष्ठाद्दातु कामो हयास्यो यतिवर बहुसेवा भारभृद्भासमानः वसति वदनमध्ये वादिराजस्य दिव्ये सरल सरस काव्यारंभ लक्ष्मी समेतः दिशतु विशद बुद्धिं वादिराजाख्यविन्दुर्विमल समय सारे वासुदेवे विशुद्धाम् चरणनलिन युग्मे निश्चलां स्वस्य भक्तिं चकित निज दयाळु पातु मां भावि वायुः कवनमपि यदीयं दिव्यपीयूषभारां निधिरिव भजतां वै मानुषाणां सुराणां विशद विमल शुद्धानन्द सन्दोहदायि प्रभवति यतिराजसोऽस्तु चित्ते मदीये। भुवनवलय मध्ये भाविनं वायुदेवं यतिवरमिममाहुर्ये जनानो विमूढाः तमसि विगतसौख्ये पादयंस्तान् विमूढान् व्यथयतु यतिराज शेषरुद्रादिनाथः। यदमलपदपद्मद्वन्द्वमासेवमानः प्रभवति किल मूर्खः प्राज्ञवर्यः प्रभावी तमृजुमतिदयाळुं भारती प्राणनाथं हृदि हृदयनिवासं प्राणिनामाश्रयेऽहम्। श्रवणमपि यदीयं श्रावयेच्छास्त्रसारं जनयति भजनं च श्रीशपादाब्जयुग्मे दलित विदलवाणी वादिसन्दोह जीव प्रवर हृदय पद्मे देहि ते सन्निधानम्। तातस्ते जगतां पतिर्हि जननी जाया रमा शारदा दासाश्चेष पुरोगमाः सुरगणा नारीगणेनान्विताः। ब्रह्माण्डाधिपतित्वमस्ति भुवने हंसाधिरूढ प्रभो किन्ते धन्यतरोऽस्ति साधुनिचये सद्वादिराज प्रभो। हयवदन पदाब्जे चञ्चरीकायमाणः कमलजनिसमानः कामितार्थप्रदानः विदितगुणवितानः श्रीपतेर्हंसयानो भुविजयवितानो भासते चासमानः। हयवदनदयाया पूर्णपात्रं सुगात्रं कमलविमलनेत्रं चर्चिताशेषशास्त्रं निखिलभुवनराजं भाविनं वैदिराजं विमलसमयभाजं वादिराजं प्रपद्ये। सुमति विमलवार्भिर्मन्दिरं मानसं नः तव विततव सत्यैः शोधयालङ्कुरुत्वं हरिचरणसरोज प्राग्र्यभक्तादिरङ्गैः विमलसदनमध्ये निर्मलाः संवसन्ति चिन्तिताशेषदानैकशीलं चिन्तयामो वयं वादिराजं चर्चिताशेषशास्त्रोरुभावं भावयामो वयं भाविवायुम्। सदये सति ते हृदये हृदये सरसस्फुरति शरमा हृदयः दयेन्न हि ते सुनुते वितते भवतीश कुतः करुणा सहिते
अतिलोलमिदं मम भो विफलं दया हृदयं कुरु भो विमलं बहुपापचयं कुरुते जयते विषयं विषयं बहुकामयते कलुषं हृदयं यदि भोजयते सहिते रमते सुमते नमते विमलं हृदयं कुरुते दया कुरुते नरतं नरतं दया सफलं वदनं कुरु मे सततं हरिपादकथाकथने निरतं नयने च हरेः प्रतिमाकलने निरते च कथाश्रवणे श्रवसि रसनं सफलं कुरु मे सततं हरिभुक्तरसाकलने निरतं हृदयं विमलं कुरु मे निरतं स्मरणे हरिपादसरोरुहयोः घ्राणं विधेहि करुणाकरदेव दिव्यनिर्माल्यगन्धनिवाग्रहणे सुरक्तं पादौ पुनः परमपावनपुण्यतीर्थयात्रादिकर्मनिरतौ नितरां विधेहि करयोर्युगलं कुरु मे सफलं हरिपादसरोरुहयोर्यजने कमलं कुरु मे सफलं सततं हरिपादसरोरुहयोर्विनतं गुह्यं विधेहि विजितं मम पापयोनिं मुह्यन्ति येन मुनयोऽपि जितेन्द्रियाश्च गुह्येन्द्रियस्य विजये भुवि दुर्लभोऽयं पुण्यात्मनां भवति सोऽपि कथञ्चिदेव पापाचारं परमविदुषां निन्दकं सात्विकानां कामाद्युक्तं कठिनहृदयं डाम्भिकं डाम्भिकानां सेवाहीनं सदयपदयोः स्वोत्तमानां जनानां माञ्च स्वामिन् दुरितनिचयान् मोचयन् उद्धरत्वम् नमः पदसरोरुहं परमपावनं ते पुनः पुनः पुनरपीहनः सकलपापनिर्मुक्तये नमन्ति रमणीयुताः चरणपङ्कजं सारुणं फणीशफणिभूषितप्रमुखखेचरायत्वरं पुनन्तु पदपां सवस्तव यतीशनः पापिनः पुनन्ति पतितान् जनान् प्रभजतो हृदा संयुतान् धरन्ति वसुधाधराः सुरगणाः सदा साङ्गनाः सुभक्तिभरसंयुताः शिरसि यान् सदा सन्नताः कामं क्रोधं हृदयनिलयं मोहमात्सर्ययुग्मं लोभं द्रोहं सुजनविषये संसृतावादिहेतुम् स्वामिन् ब्रह्मन् विशदसुदया वीक्षयापाहरत्वम् दास्यं मह्यं प्रदिश सततं पादयोर्भाविवायो त्वत्कीर्तनं सकलशास्त्रविचारहेतुः त्वत्सेवनं भवति मोक्षपदैकहेतुः त्वत्सङ्गमः सुरनदीमुखदिव्यतीर्थयात्राधिको भवति भो न हि संशयोऽत्र सच्छास्त्राभ्यसनं मनोगतमिदं नित्यं समीरार्य भो सद्यः कारय जीवनं मम सदा सार्थं विधेहि प्रभो कायोऽयं कमनीय गच्छति कदा नाहं विजाने ध्रुवम् तावत् पूर्णकृपां विधेहि भवतो दासानुदासे मयि दास्यं देहि दयानिधे प्रतिदिनं त्वत्पादपङ्केरुहे दास्येनान्न कृते परस्य परतो नार्थव्यपेक्षां पुनः तद्दास्ये सति निश्चले च नितरां निर्हेतुके प्राणिनां किं न प्राप्य मुरङ्गनाथ शयन प्रेमास्पदाराधिता सुजनसुदय सूर्यव्रातचूडामणित्वं ललितसुरसवाणी वाग्विभूतिं विधेहि
सगुर्रति विशालागाधबोधः प्रभावी प्रभवतु मम नित्यं प्रेष्ठदशिष्टवर्यः मुनिभिरपि सुराग्रैरत्नकोटीरमूर्ध्ना प्रणतविलसदङ्घ्रिप्रान्तकान्तिर्नितान्तम् भुवि भुवनसुराग्रैर्भारतीजानिरीशो भवतु मम मनस्थः शास्त्रतत्त्वार्थसिद्ध्यै विषयमिह दयाळुः स्वस्वरूपे निजानाम् परिहर हरिलोकावाप्तये प्राप्तकामः ऋजुगणगणनायां संशयं चापहृत्य प्रदिश सुमतिमद्धा स्वस्वरूपे निरूढाम् शुभसमय विचारे मां विदग्धं विधेहि क्षणमपि निजबन्धो नो निरर्थं विधेहि भीष सकलकृत्याचार संचारलक्षम् विमतसमयवादे तत्पुरस्फूर्तिमन्तम् त्वयि विशदविबोधे भक्तिवैराग्यसिन्धौ सकलसुजनबन्धौ सुप्रसन्ने सतीशे सकलभुवनमध्ये लभ्यमिष्टं किमस्ति प्रभवति समभीष्टं किं विचित्रं विशिष्टं संसारतापत्रयमेतदीश शीघ्रं निवार्य परिपूर्य मनोरथं मे सच्छास्त्रपारमनिशं प्रविचारयामीत्येवं प्रपाहि परमादरमत्र दत्त्वा लावण्याब्धिः सकलजननी भारती कोमलांगी विद्युद्दीप्तप्रवरवसना कल्पसम्भूषितांगी कल्याणांगं कमलकबरीभूषिते चोत्तमांगे धत्ते यस्य प्रवरविलसत्पादपीठं सुभक्त्या सत्वं गुरुस्तव तव वशस्थितभारतीं तां सम्प्रेर्य वर्यतया हृदये मदीये संस्थापयाद्य तव दिव्यगुणौघवाणी सम्प्राप्तये वचसि दीप्तकृते कृतान्ते पदसरोरुहेरतिरिहास्तु मे परमपावने भुवनवल्लभा अजपदार्हते विजयते तरां सदसि नाकिनां सदयते यशः हरिपदबहुनिष्ठशिष्टसङ्घेष्टलोकत्रयविदितविशिष्टाचार्यवर्याङ्घ्रिरेणुः पटुरखिलनिजैः पाटने मां पुनातु प्रवहति किल यत्र प्रेमधारा नराणां पदतलमतिताम्रं कम्रमानम्रराजद्विमलविविधरत्नाकीर्णकोटीरकाग्रे परिधृतमतिभक्त्या भाविनं नाकिवृन्दैः विलसतु हृदयान्तः सद्गुरो नो नितान्तम् प्रपदमपि निदानं सम्पदापत्तियुग्मे सुजनकुजनजाते कूर्मवद्वर्धमानम् लसति विलसदङ्घ्रे सद्गुरोर्गूढगुल्फम् मृदुविमलमपूर्वं भारती प्रेमपात्रम् करिकरनिजजङ्घे साधुसङ्घाति हृद्ये हृदयनिलयमध्ये भाविते भावपूर्वं भुवि भुवनसुराग्रैर्देवताभिर्द्युलोके वयमपि समभीष्टावाप्तये भावयामः वाचां युद्धे सरसि विदुषां सम्प्रवृत्ते च सेनां तर्काश्वां तामतुलसुरथैः संयुतामागमग्रैः युक्तां चित्तप्रवरविलसत्पत्तिभिर्नागसङ्घैः दोषाख्यानैः प्रदिश विशदां वैरिणां वारणाय सत्त्वादिराजपदसारसदुर्गमुग्रषड्वैरिवर्गविजयाय समाश्रयेऽहम् लोके तथा हि वसुधा प्रभवः समस्ता दुर्गस्थले ननु वसन्ति रिपून् विजेतुम्
श्रीवादिराज तव नास्ति समो हि लोके त्वं साधु साधुनिचये नितरां गरीयान् व्यासो ह्यसूत्रयदिदं खलु सूत्रकारः संसाधिताखिल परावरभावईशः संचिन्तनं भवति पापविनाशहेतुः सज्ञानसन्ततसुभक्तिविरागहेतुः कुष्ठादिरोगलयकृत विमलप्रबोध पादारविन्दयुगलस्य तव प्रवीरा पादारविन्दयुगलं स्मरतां स्मरस्य बाणेन बाधितमदोत्कटमानसानां सन्तन्वतामपि सदा विषयानुरागम् संसारसागरतरी तरणे जनानाम् दासाय देहि सततं सकलाघमूलनिर्मूलनाय पदसारसचिन्तनं मे दासानुदास्यमपि दास्यति शेषशय्या संजायि पूर्णकरुणास्पदतां जनस्य सर्वं विहाय शरणं चरणं शरण्य संकामये कमललोचन तत्प्रदेहि स्नेहं नितान्तमचलावलयाधिनाथ सन्त्याजयाघविषयेषु विनाशकेषु श्रीमत्तुरङ्गवदनामलपादपद्मभृङ्गप्रदेह्यलवचिद्धनवादिराज संसारसिन्धुतरणे अमलभक्तिनौकाम् पत्यौ हरौ सदयमङ्गलदेवतायाः श्रीमन्महीधरकुलोद्भव वासुदेवनामाव्यधत्त गुरुराज गुरुस्तुतिं हि स्तुत्यानया गुणनिधिर्बहुदोषदूरः सम्प्रीयतां मम सदा गुरुराश्ववक्त्रः इति श्रीमद्वायु हनुमभीम मध्व आदिराज गुरुमंतर्गत माधव रामकृष्ण वेदव्यास हयग्रीवात्मक श्री त्रिविक्रम प्रियताम प्रीतो भवतु श्री भावी मारुतीशार्पणमस्तु श्री भट्टद वासुदेवाचार्य रचित श्री गुरुराज स्तोत्रम संपूर्णम्। ओम श्री व्यासराज स्तोत्रम विजेन्द्र भिक्षु विरचितम वंदे मुकुंदमरविंद भवादि वंद्यम इंदिरा प्रददमे जगमाकटाक्षम बंदीकृतामरममन्दमतिं विदध्यात् आनन्दतीर्थहृदयाम्बुजमत्तभृङ्गः श्रीव्यासयोगी हरिपादरागी भक्तातिपूगी हितदक्षसद्गीः त्यागी विरागी विषयेषु भोगी मुक्तौ सदा गीतसुरेन्द्रसङ्गी लक्ष्मीशपादाम्बुजमत्तभृङ्गः सदा दशप्रज्ञनयप्रसङ्गः अद्वैतवादे कृतमूलभङ्गः महाव्रतीशो विषयेष्वसङ्गः सदा सदा यक्तमहानुभावः भक्ताघतुलोच्चयतीव्रदावः दौर्जन्यविध्वंसनदक्षरावः शिष्याश्च यो यच्छति दिव्यगावः अद्वैतदावानलकालमेघः रमारमस्नेहविदारिताघः वाग्वैखरी निर्जितसज्जनौघः मायामतौ व्रातहिमे निदाघः मध्वसिद्धान्तदुग्धाब्धिवृद्धिपूर्णकलाधरः व्यासराज